Now we are giving the ball codum to the sponsors. First we will call the platinum sponsors to take the donation. Any platinum sponsors are here? $251 sponsors. Any 251 sponsors are here? Please take the big collection. Platinum sponsors. 251 sponsors. Any 251 sponsors? All the gold sponsors and other sponsors. All the sponsors, rest of all the sponsors, please take the collection. Hold it carefully. Sponsors, family for one. Sorry? Oh, yeah. Give it to the sponsors. What is it going to be? Have money in the right way. Have money in the right way. Don't please anybody. Don't manipulate. Our principle. You guys sit the right in chat. Don't limit everything to one person. Okay, please. Don't limit to one person. You have as we have as we all the sponsors take the sponsor collection. Platinum sponsors will take the bigger collection. Yes, one per family. Any sponsors who have not done the sankalpa, please come to the front and do the sankalpa. Be there. We will tell you. Be there only. Be there only. We will tell you. Sponsor here. 51. Yes, if you have no sponsor here, all the sponsors got, then rest of everyone please take. Since how long you have been in Minnesota, Doctor? 2028. I was in California. You came for studies here? Yes, sir. For job, I moved to US 2012. All please take the ball codum. Right there, don't go the. Please hold the collection. Once we distribute, we will start the. Mumbai. From 2001.
नूतन वर्षे सदाकाल आरोग्य भाग्यता सिद्ध्यर्थं वल्ली देवसेना समेत सुब्रह्मण्य प्रसाद सिद्ध्यर्थं विशेष आल्कुड इति नामाङ्कित क्षीरघट अभिषेकाख्यम् आचार्यमुखेन अद्य करिष्ये। सर्वस्यां सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयति। வெற்றிவேல் முருகனுக்கு வீரவேல் முருகனுக்கு சக்திவேல் முருகனுக்கு. We will take with the veil. Our Kalpana Mahasam, follow the Yogi. Ashashishana Vrishabana Yatmakanathanaha Shomanashcharishanina Sanjandalani Vishajena Veerashana Adayatsa. Everybody knows that. He is the father for तदिन्द्रेण देव तत्सहद्वैरोदविषुहस्तेन विष्णाः सैषहस्तेस्तनिषङ्गिभिर्वशी सद्यसृष्टासेन इन्द्रो गणेन सकं सृष्टदित्सोमपाकाहु शब्दो ओर्वदन्मा प्रतिहिताभिरस्ताः बृहस्पते परिधीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रपञ्चं सेनाः प्रणोदिवाचन्नस्माकमेध्यगितारथानाः गोत्रविदं गोविदं वज्रवाहन्तेन्तवत्मप्रमणं तमोजसा इमगुं सजाता अतवीरयत्वमिन्द्रगुं सखायो दुसगुं तमध्वं बलविज्ञायस्तविदः प्रवीरः सहस्वान् वाची सहमान उग्रः अभिवीरो अभिसर्वासभोगा चैत्रमिन्द्ररथमातिष्ठगोविद अभिगोत्राणि सहसा गाहमानो दायो वीरशतमन्युरिन्द्रः दुष्टवनः पुनराषाढयुध्योस्माकं सेनानवतुप्रेक्षो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरकेतु सोमः देवसेनानामभिवन्दतीनां जयन्तीनां मरुतो हिंपत्रेः इन्द्रस्य विष्णो वर्णस्य राज्ञमादित्यः मरुतां शब्दमुग्रं महामनसा भवनज्यमानां दोषो देवानां जयतां आदित्यानां वा एतद्रूपं यल्लाजाः यल्लाजे ध्रुवति Once you drink the Palkuram, please come here and give it to the one of our volunteer. Whoever you can sit down. Please, please. सर्वं जयते हरो हरा ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो भूत्वा अत्यतिष्ठत्यशाङ्कुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायाकिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थ उदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं चक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो
यज्ञे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयाततः गावो हजज्ञे तस्मात् तस्माच्चातादगावयः यत्पुरुषं यदतुः तथिताव्यकल्पयन् मुखं किमस्य कौ बाहु स्य मुखमासीत् बाहूराजन्यः कृतः पूर्वोदस्य यद्वैश्यः प्रज्ञां शूद्रो अजायत सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोऽभ्यो समवर्तत श्रोत्रात् तथा लोकादिकल्पयन् वेदाहमेतं पुरुषमादित्यवस्तुभासे सर्वाणि रूपाणि विचिन्त्यधीरः नामानि कृत्वा विपदनियतास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् पदुषश्चतस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रसमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताथे तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवते नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यातपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये रजं ब्राह्मण्यरयन्तः देवा अग्रे तदब्रुवन् यस्यैवं विद्यात् तस्य देवा असन्तशे ह्रीश्चते लक्ष्मीष्टपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु केशजं शन्नो अस्तु विपदे शञ्जवष्पदे ॐ शान्ति शान्ति शान्तिः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुं शमयतु अन्तरिक्षं शान्तं तद्वायुना शान्तं तन्मे शान्तं शुचगुं शमयतु यो शान्ता सा विद्येन शान्ता सा मे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षं शान्तिर्यो शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहं शान्त्या सर्वशान्त्या वाक्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः हे हश्रेश्चक्रेश्चतुर्दश